पार्वती स्तुतिः। ब्रह्मादय ऊचुः त्वं माता जगतां पितापि च हर सर्वे इमे बालका तस्मात् त्वच्छिशुभावतः सुरगणे नास्तीव ते सम्भ्रमः। मातस्त्वं शिवसुन्दरी त्रिजगतां लज्जास्वरूपायतस्तस्मात् त्वं जय देवि रक्ष धरणिं गौरी प्रसीदस्वनः। त्वमात्मा त्वं ब्रह्म त्रिगुणरहितं विश्वजननी स्वयं भूत्वा योऽसीत् पुरुषविषयाहो जगति च करोस्येवं क्रीडां स्वगुणवशतस्ते च जननीं वदन्ति त्वां लोकाः स्मर हरवर स्वामी रमणीं। त्वं स्वेच्छावशतः कदा प्रतिभवस् संसेन शम्भुपुमान् स्त्रीरूपेण शिवे स्वयं विहरसि त्रैलोक्यसम्मोहिनी। सैव त्वं निजलीलया प्रतिभवन् कृष्णः कदाचित् पुमान् शम्भुं सम्पतिकल्प्य चात्ममहिषीं राधां रमस्यम्बिके। प्रसीद मातर्देवेशी जगद्रक्षणकारिणी विरमत्वमिदानीं तु धरणीरक्षणाय वै। जय जय श्रीमद्भागवते महापुराणे ब्रह्मादयै कृता पार्वती स्तुतिः सम्पूर्णम्।